तृतीयोऽध्याय। संजय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणं विचिदन्त्रमिदं वाक्यमुवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमेषमुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन। क्लेब्यं मा स्म गमः पार्थ नेतत्त्वयुपपर्कते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुनोवाच कथं भीष्मामहं शङ्खे द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुभेक्षमपि लोके हत्वार्थकामास्तु गुरूनिहेव भुजीय भोगानरुधेर्प्रदिग्धान् न चेतदित्मकतरन्नगरीयो अद्राजयेम यदि वा नो जयेयु यानेव हत्वा न जिजीविषाम स्तेव स्थितः प्रमुखे धार्तराष्ट्रा। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसमुढचेतः यच्छेयस्यानि चित्तं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमत्वां प्रपन्नम् न हि प्रपश्यामि ममापनोर्कात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपन्नमृतं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुण्डाकेशः परन्तप ययोच्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विशदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रथमावादाच्च भाषते गतासु न गतासुच्च नानुशोचति पण्डितः। न त्वेवाहं जातु नाशं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यते। मात्रा स्पर्शान्तु कौन्तेय शीतोष्णसुखदुःखदः आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखं सुखं धीरं सोऽमूर्तत्वाय कल्पते। नाशतो वर्धते भावो नाभावो वर्धते सतः उभयोरपि द्रष्टोस्तत्त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्वृत्ति येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कच्चित्यकर्तुमर्हति। अन्तवन्त इमे देहा नित्यशोक्ता शरीरिणः यनाशिनो प्रमेयस्य तस्माद्गुह्यस्य भारत। य एन वेत्ति हन्तारं य चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं धातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयान्ति नवानि देहि
नैनं छिदन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अचेकोऽयमदाह्योऽयं क्लेशो शोष्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि धृतो मृत्यु ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आचार्यवत् पश्यति कच्चिदेनमाचार्यवद्दति तथैव चान्यः आचार्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कच्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि सावेक्ष्य न विकम्पितुमर्हसि धर्मान्द्रियुथा चेयोऽन्यः क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमवाप्नुतं सुखिनः क्षत्रिया पार्थ लभन्ते युतमीर्दशम् अथ चेत्तमिमं धर्म्य संग्रामं न करिष्यसि तथा स्वधर्मकीर्ति च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यति ते व्ययां स्वभावितस्य चाकीर्तिर्मरणादतिरिष्यते भयाद्रणादुपरतं मज्जन्ते त्वां महारथः एषा च त्वं बहुमत्तो भूत्वा यास्यसि लाघवम् अवाच्छन्दवादाच्च बहून् वदिष्यति तवाहितः निदन्तस्त्वं सामर्थ्य ततो दुःखतरं नु किं हतो वा प्राप्यसि स्वर्ग्य जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व नैव पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धियोगे त्विमा शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखाहन्त्वा स्वबुद्ध्यो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदद्विपाक्षित वेदवादरताः पार्थ नान्यदस्ततिवादिनः कामात्मानं स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तपायन्तचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विजयते त्रिगुण्या विषया वेदां निस्ते गुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्गोगम्येक्षात्मवान् यावानर्थयुधपाने सर्वत्र सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मणेवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते क्षङ्गेस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गत्यक्त्वा धनञ्जय सिद्धसिद्ध्यो समो भूत्वा समत्वं योगयुज्यते दूरेण हव्यरं कर्म बुद्धियोगाद्रनग्जय बुद्धो शरणमन्विच्छ कृपणः फले हेतवा
बुद्धियुक्तो जहातिह उभे सुकृतदुष्कृते तस्मार्तो गाययुज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्तः पदं गच्छत्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यश्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थायते निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञः का भाषा समाधिस्य केशव स्थितद्धि किं प्रभाषित किमासीत व्रजेत् किमि। श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनेवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु सुखेषु विगतस्पृहः वितरागभयक्रोधः स्थितर्तिर्मुनिरुच्यते यः सर्वत्राभिस्नेहतस्तप्राप्य शुभाशुभं नाभिनन्दते न दृष्टे तस्य प्रज्ञा प्रतिष्ठिता यदा संहरेते चायं प्रमोघ्ननिव सर्वशः इन्द्रियाणि निन्द्रियार्थभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्यं परं दृष्ट्वा निवर्तिते ययतो हापि कौन्तेय पुरुषस्य विपक्षित इन्द्रियाणि प्रमार्थिनि हरन्ति प्रसम्भवमनः तानि सर्वाणि संयम्य युक्त आसीत् तत्परवशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुषः सङ्गस्ते पुष जायते सङ्गच्च जायते कामः कामक्रोधोऽभिजायते क्रोधा भवति समोहः समोहः स्मृतिविभ्रमः स्मृतिभ्रष्टात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयानिन्द्रियेश्वरन् आत्मवशेर्विधेयात्मा प्रजादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो हासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चाक्तुस्य भावना न चाभावयतः शान्तिरशान्तस्य कुलत्सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधयते तदस्य हरति प्रज्ञां वायुर्नावमिवाभसि तस्मादस्य महाबाहो निर्गुहितानि सर्वशः इन्द्रियाणि निन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमि यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलं प्रतिष्ठं समुद्रमापः प्रवशन्ति यद्रत् तद्रत् कामायं प्रवशन्ति सर्वे स शान्तिमाप्नोति न कामकामौ विहाय कामानयः सर्वानामुपास्वरति तुप्रुः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्यानुव्युप्यति स्थित्वा श्यामत्कालेऽपि ब्रह्मा निर्वाणमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम 3. अध्यायः।